अथ चतुर्थोऽध्यायः। श्रीदत्तात्रेयावतारः। श्रीदत्तात्रेयाय नमः। श्रीगणेशाय नमः। एवं शिष्यस्य सम्प्रश्नं श्रुत्वा सिद्ध उवाच तम्, साधु साधु त्वया पृष्टं प्रीतिर्गुरुपदे स्थिते, धन्या मान्यास्ति ते वाणी त्वं हि शिष्यशिखामणिः। त्वत्प्रश्नश्रवणेनैव गुरुलीला स्मृतादितः, प्रश्नस्तेयं समीचीनः सादरं कथयामि ते। आरभ्य सृष्टितः सर्वम् अत्रेर्जन्मादि यत् श्रुतं, पुरा कल्पाम्बुधौ लीना विश्वसृष्टिरशेषतः। नारायणो वेदगीतो जलशायी तदाभवत्, रेतो रूपेण मनसा सकामोण्डं पुरा सृजत्। पुरा कल्पे यत्र लीना नानाचेतनवासनाः, हिरण्यगर्भसंज्ञं तद्ब्रह्माण्डं देववत्सरम्, स्थित्वा भिन्नमभूत् तत्र सर्वोत्पत्तिश्रुतिरिता। स्वर्भूतले द्वेषकले विधात्रा निर्मिते मले, भुवोधः सप्तलोकास्युरूर्ध्वं सप्तसुतेजसः। विष्णोर्नाभेरभूद्ब्रह्मा स चतुर्दशलोकसृट्, मनसा देहतश्चापि दिक्कालादीन् ससर्जसः। सृष्टिं वर्धयितुं चाग्रे ब्रह्मा विष्णोरनुज्ञया, तपस्तप्त्वापि चतुरः पुत्रान् सप्त च सोऽसृजत्। मरीचिरत्र्यङ्गिरसौ पुलस्त्यः पुलः क्रतुः, वसिष्ठ इति सप्तैते मानसा ब्रह्मणः सुताः। शतरूपामनुब्राह्मौ देवहूतिः सुता तयोः, छायोत्थकर्दमस्त्री तत्पुत्र्यो ब्रह्मसुतैर्वृताः। विधातृनेत्रजस्यात्रेर्धर्मपत्नी पतिव्रता, अनसूया वेदगेया जगदम्बैव केवलम्। तस्याः सुलक्षणायाः कः शक्तः सौन्दर्यवर्णने, यस्याः पुत्रो हि नक्षत्रनाथश्चन्द्रोऽत्र विश्रुतः। पतिसेवारता नित्यं तां विज्ञाय तपस्विनीं, भीता इन्द्रादयो देवा स्वर्गैश्वर्यं हरिष्यति इति मत्वा मरवरा इन्द्राद्या शरणं ययुः। ब्रह्मविष्णुहरांस्तेभ्यः सती ख्यातिं न्यवेदयन्, इन्द्रः प्राह महादेवा अत्रिपत्नी पतिव्रता। तदाचारदधीरा स्मः स्वपदच्युतिशङ्कया, भजते या पतिं भक्त्या मनोवाक्कायकर्मभिः। अतिथीनां तथातिथ्ये स्वप्नेऽपि विमुखा नहि, स्वकरस्पर्शतः साध्व्याः तापो ननु भविष्यति इति मत्वा तु तपनो मन्दं तपति भीतिमान्। भीतभीतस्तथाप्यग्निः शीतलत्वं हि वाञ्छति, वायुश्च चकितो वाति
मन्दं मन्दं सदैव हि धरां मृदुतरा जाता तस्याः काठिन्यशङ्कया शापं दास्यति सा किं न इति भीतानता वयं तपः प्रभावात् कस्यापि स्थानं सापहरिष्यति सानुगृह्णाति यं सोऽपि रङ्कोऽप्यस्मान् विजेष्यति अत्रोपायमपायघ्ना जगदीशा विचार्यनः पदभ्रंशो यथा न स्यात् तथा कुरुतमाचिरम् अनुग्रहो न भवतामस्मानुपरि चेत्तदा स्थास्याम एव तद्वारि दासभावं समाश्रिताः इत्थं देववचः श्रुत्वा ब्रह्मविष्णुमहेश्वराः क्रुद्धा ऊचुरहो जाता किमेवं सा पतिव्रता गत्वा स्याव्रतभङ्गं तु कृत्वा यद्वायमालयम् गमयित्वा पुनः शीघ्रमायास्यामः सुरोत्तमाः त्रयोऽपीति प्रतिज्ञाय भूत्वा ते तिथयो मलाः आगता आश्रमपदमत्रेरिव बभुक्षिताः गते मुनावनुष्ठातुं ब्रह्मविष्णुमहेश्वराः अनसूयामनुप्राप्य प्राहुस्तां भिक्षुका इव मातर्बुभुक्षिता स्मोद्य देह्यन्नं त्वरितं शुभे अथवा नेति चेद्ब्रूहि गच्छामोऽन्यत्र माचिरम् सदा तवाश्रमपदे तृप्यन्त्यभ्यागता इति कीर्तिं श्रुत्वाद्य सम्प्राप्ता यथेच्छसि तथा कुरु इच्छा भोजनदात्री त्वमिति श्रुतिपथं गतं यशस्ते दूरतः प्राप्ता इच्छा भोजनकाङ्क्षया इति श्रुत्वा वचस्तेषामनसूया प्रणम्यतान् पादौ प्रक्षाल्य पीठेषु प्रीत्या समुपवेश्य च दत्त्वार्घ्यादि च सम्पूज्य गन्धपुष्पादिभिः शुभैः प्राहाह्निकं समाप्तं चेत् सिद्धमन्नं ददामि वः ऋषयस्तपसे याता इति श्रुत्वा वदन्त्रयः चिरादृशय एष्यन्ति शीघ्रं नो देहि भोजनम् इति श्रुत्वा गिरस्तेषाम् आनयित्वा गृहान्तरम् आसनेषुपवेश्या सावन्नं दातुं प्रचक्रमे गृह आसाद्य पत्राणि रङ्गवल्ल्यादिरञ्जिते अभिघार्य समारेभे परिवेष्टुं मनस्विनी ऊचुस्तेतिथयः साध्वी त्वमभीष्टप्रदासि चेत् याञ्चां नः सफलं कर्तुमनसूये त्वमर्हसि नग्ना भूत्वा त्वमस्मभ्यम् अन्नं देहीति काङ्क्षितम् नो चेन्नेति वदाशु त्वं गच्छामोऽन्यत्र सत्वरम् इति श्रुत्वा गिरस्तेषां स्वगतं प्राह सा सती एते कारुणिका एव महापुरुषलक्षणाः विमुखाश्चेदतिथयो यद्गृहात् तद्गृहं वनम् उल्लङ्घ्यते चेद्वचनं यास्यन्ति विमुखा इमे
निर्मलं मानसं मेऽस्ति किं स्यात् कामखलेन मे पत्युस्तपोबलं भूयस्तन्मे भवति तारकम् एवं विचार्य मनसि सानसूया पतिव्रता भोजनं वस्तथा दास्ये भोक्तव्यं स्वस्थमानसैः इत्युक्त्वा पाकसदनं गत्वा ध्यात्वा पदं मुनेः बाला एते ममेत्येवं विचिन्त्य वसनं जहौ नग्ना सती समादाय यावदन्नं ददाति सा तावत्ते बालका जाताः प्रभवोऽपि यशस्कराः त्रीन् बालकान् समालोक्य किञ्चिद्भीता सती सुधीः आगत्य तान् समाश्वास्य सम्प्राप्ता परमां मुदं रुदतः त्रीनपि सुतान्नमाश्वास्य पुनः पुनः क्षुधितान्वीक्ष्य चकिता यावत्तावत् पयोस्रवत् एकमेकं समादाय पाययित्वा पयो मुदा क्षुधितान् तर्पयामास नालं यत्तृप्तये मखाः अहो भाग्यमत्रिपत्न्यास्त्रिमूर्तयः यद्दुग्धपानतस्तृप्ता इदं साध्वीतपः फलम् तिष्ठन्ति जठरे यस्य भुवनानि चतुर्दश स विष्णुस्तत्पयः पानात् तृप्तो भूत् किं ब्रुवेधिकम् चतुर्मुखसृष्टिकर्मश्रान्तो नक्तं दिवं विधिः ससतीस्तन्यपानेन ब्रह्मा तृप्तिं गतो द्रुतम् कर्पूरगौरो फालाक्षो रुद्रः पञ्चमुखोऽपि यः कालाग्निसदृशः सोऽपि तृप्तः साध्वीरसग्रहः तपोबलमिदं त्वत्रेः समानान्यानसूयया या त्रिमूर्तिप्रसूर्जाता ख्याता या भुवनत्रये उत्थाप्य बालकान् प्रीत्या लालयामास सा सती शाययित्वाथ पर्यङ्के सुस्वरं मधुरं जगौ सा सर्वोपनिषत्सारभूतैर्गीतैः सुरञ्जितैः सप्तस्वरैश्च सहितं सुस्वरं तद्यशो जगुः अत्रान्तरे त्रिर्भगवान् मध्याह्ने सतपोवनात् समाप्य नैत्यकं कर्म निजाश्रममुपागतः आकर्ण्यसोनसूयाय गीतशब्दं मनोहरं बालकाश्वासनं चापि प्रियां पप्रच्छ सादरम् आदितः कथितं सर्वं तया सोऽपि तदा मुदा ध्वात्वा तपः प्रभावेन ज्ञात्वा नत्वा ननामतान् नमन्तमत्रिमालोक्य गायन्तीं सुदतीं सतीं विज्ञाय च तयोर्भावं प्रसन्ना अभवन्त्रयः पालके बालरूपेण स्थिता अपि च ते त्रयः प्रादुर्भूय स्वरूपेण साधु साध्वितितौ जगुः तुष्टा स्मो युवयोर्भक्त्या दास्यामो वाञ्छितं द्रुतम् उवाचात्रिः सतीमेभ्यो
वरं वरयकाङ्क्षितम् प्राहानसूया प्राणेश भवद्भावप्रभावतः प्राप्ता एते सुतानेभ्यो वृणुध्वमधुनेदृशान् इति सती वचनं मतिरञ्जनं मुनिवरोऽभ्युपगम्य सुपावनम् अथ तथेति सवौर इमे मराः सुरवरा अभवन्वरदाः पराः मुनीश्वर यथेच्छाते तथा भवतु ते गृहे अस्मदंशभवा बाला स्थिता यास्यामहे वयम् इत्युक्त्वा ते ययुस्वं स्वं धाम ये भिन्नविग्रहाः बाला भूत्वाथ तेऽत्रापि संस्थिता अत्रिवेश्मनि तान् पुपोषानसूयापि ब्रह्मविष्णुमहेश्वरान् श्रीदत्तचन्द्रदुर्वासः संज्ञितान् लोकपूजितान् दुर्वासाश्चन्द्रमाश्चैव संस्कृतौ मातरं मुदा प्रार्थयामास तुर्गन्तुं कृतप्रज्ञौ महामती दुर्वासा आह जननि तपस्तप्तुं सुपावनि गच्छामि देह्यनुज्ञां मे तीर्थदर्शनकाङ्क्षिणे चन्द्रो वददहो मातर्यास्येऽहं चन्द्रमण्डलम् नित्यं ते दर्शनं मेस्तु देह्यनुज्ञां हिमाखिदः श्रीदत्तोऽयं त्रिमूर्त्यात्मा सदा युष्मत्समीपगः तिष्ठत्येव न सन्देहो नान्यथा मे वचः सति श्रीदत्तो भगवान् विष्णुः सर्वं विष्णुमयं जगत् नानेन ते वियोगोऽस्तु तव चित्तानुसारिणा एवमुक्त्वा तदा ज्ञप्तौ जग्मतुर्भुवि पर्यटन् दुर्वासाः प्रापचन्द्रस्वमण्डलं योऽब्धिजः पुनः अनसूयागृहे तस्थौ श्रीदत्तस्त्रिगुणात्मकः गुरोः परम्परायास्तु मूलपीठमिदं परम् सिद्धेन कथिता नाम धारकायत्वियं कथा अथ तुष्टः पुनः प्रीत्या सतं पप्रच्छ सादरम् सिद्धयोगेश्वर जय जय भक्तमनोहर ज्ञानमूर्ते कृपासिन्धो साधो संसारतारक तव प्रसादात् ज्ञातेयमनसूया सती कथा त्वं तारको योगिराजः प्रार्थनां मे वधारय दत्तात्रेयावतारोऽयं कथितो विस्तरेण मे अपरोऽप्यवतारोऽस्य कथं जातो महीतले विस्तरेण वद स्वामिन् कृपां कृत्वा ममोपरि त्रिमूर्तेरवतारस्य लीला कस्मा अलं भवेत् एवं पृष्टः प्राह शिष्याय सिद्धः शुद्धः प्रीत्या यां कथां तां प्रबुद्धः वक्षत्यग्रे साधु गङ्गाधराख्य विप्रापत्यं यत्सरस्वत्यभिख्यम्
स्वस्ति श्रीसिद्धनामधारकसंवादरूपेण सरस्वत्याख्यगङ्गाधरात्मजविरचित नरसिंहसरस्वत्युपाख्यानसंज्ञित महाराष्ट्रभाषान्वित गुरुचरित्रसमानार्थायां वासुदेवानन्दसरस्वतीयतिविरचितायां श्रीगुरुसंहितायां ज्ञानकाण्डे चतुर्थः